ईपीजी पाठशालायां समेषाम् अत्र स्वागतं सुस्वागतं। सर्वेभ्यो नमो नमः। मम नाम डॉक्टर विष्णुपद महापात्रो अस्ति। श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्य न्याय वैशेषिक विभागे सहाचार्य रूपेण कार्यरतो अस्मि। मत्कृते निर्धारित पाठ्यग्रंथ विद्यते न्याय सिद्धांत मुक्तावल्याः प्रत्यक्ष खंडः। तत्र न्याय सिद्धांत मुक्तावल्याम् आदौ प्रत्यक्ष खंडः, अनुमान खंडः, उपमान खंडः, शब्द खंडश्च विद्यते। तदनन्तरं च मनोनिरूपणं, स्मृति निरूपणं, गुण निरूपणं च प्रकरणं विद्यते। प्रत्यक्ष खंडेपि आदौ पदार्थानां उद्देशक्रम विद्यते। तत्र वैशेषिक तंत्रे ये द्रव्यादयः सप्तपदार्थाः सन्ति, तत्र नैयायिकानां जो हि अभिमतः षोडश पदार्थ भागः विद्यते, तेषां प्रमाणादि षोडश पदार्थानां सप्त पदार्थेषु अंतर्भावात् नैयायिकैः तत्र विरोधः नैव प्रदर्श्यते। अतएव न्याय वैशेषिके तंत्रे सप्त पदार्थवादः प्रसिद्ध इति कथनेनापि तत्र पूर्वम् अस्माभिः ये द्रव्यादयः सप्त पदार्थाः सन्ति, तेषु सप्त पदार्थेषु द्रव्य गुण कर्म इति पदार्थत्रयस्य निरूपणम् अस्माभिः पूर्वं कृतं। सम्प्रति तु सामान्य विशेषयोः पदार्थयोः स्वरूपमत्र प्रकाश्यते। तत्र द्रव्य गुण कर्मसु विद्यमाना एका जाति भवति, सा जातिरेव अत्र सामान्यमिति सामान्य पदार्थ रूपेण व्यपदिष्टो विद्यते। तत्र सामान्यस्य किं लक्षणम् इति जिज्ञासायां कारिकावलिकारैः आदौ सामान्यस्य एव विभाग प्रदर्शित, लक्षणं नैव उपपादितः। तत्र सामान्यस्य किं लक्षणम् आदौ वक्तव्यं। कुत इति चेत् सामान्य लक्षणम् अन्तरा विशेष जिज्ञासा न भवति। आदौ सामान्य लक्षणमेव ज्ञातव्यं, तदनन्तरं तु तस्य सामान्यस्य विभागः प्रदर्शनीय इति रीतिम् अवलम्ब्य अत्र आदौ सामान्य लक्षण विषये कापि चर्चा उपस्थापनीया। तत्र इदमपि अवधातव्यम्, अस्माभिः लक्षणं क्रियते, तस्य लक्षणस्य किं प्रयोजनं तदपि वक्तव्यम्। व्यावृत्तिर्व्यवहारो वा लक्षणस्य प्रयोजनम्, अर्थात् लक्षणस्य प्रयोजनं भवति व्यवहारः व्यावृत्तिर्वा। व्यवहारोपैकं लक्षणमपि भवति, एकस्य अपरस्मात् भिन्न इति व्यावर्तयितुमपि लक्षणम् अस्माभिः क्रियते। तत्र लक्षणस्य किं स्वरूपम् इति जिज्ञासायां तत्र उच्यते न्याय वैशेषिकैः अतिव्याप्ति, अव्याप्ति, असंभव, दोषत्रय शून्यत्वं तत्र लक्षणस्य लक्षणं भवति। पुनः उच्यते तत्र का अतिव्याप्ति, लक्ष्यवृत्तित्वे सति अलक्ष्यवृत्तित्वम् अतिव्याप्ते लक्षणं भवति। यतो हि असाधारण धर्मो लक्षणं भवति, एवञ्च शास्त्रप्रवृत्तौ अपि कारणत्रैविध्यं प्रतिपादितं विद्यते। त्रिविधा चास्य शास्त्रस्य प्रवृत्तिः उद्देश्य लक्षणं परीक्षा चेति इति न्यायभाष्यकारैः यत् सूचितं तमेव तत्त्वम् अत्र स्वीकृत्य विश्वनाथैरपि अत्र आदौ पदार्थ उद्देश्य कृतः। तर्हि द्रव्य गुण कर्म सामान्य विशेष समवाय अभावा इति ये सप्तपदार्थाः सन्ति, तेषां नाममात्रेण संकीर्तनं तु तत्र पूर्वं कृतं, परन्तु तेषां लक्षणमपि वक्तव्यं। तर्हि लक्षणस्यापि लक्षणं वक्तव्यम् इति धिया तत्र दोषत्रय शून्यत्वम्, अव्याप्ति अतिव्याप्ति असंभव दोषत्रय शून्यत्वं यत् लक्षणस्य लक्षणम् आचार्यैः स्वीकृतं, तत्र अतिव्याप्त्या किं लक्षणम् इति जिज्ञासायाम् अस्माभिः उच्यते लक्ष्यवृत्तित्वे सति अलक्ष्यवृत्तित्वम् अतिव्याप्ति। यदा तु गोः कीदृशं लक्षणमिति जिज्ञासायाम् अस्माभिः उच्यते शृङ्गित्वं गोत्वमिति। एतादृशं लक्षणं तु नैव समीचीनं। कुत इति चेत् अत्र अतिव्याप्तिदोषः विद्यते। कथमिति चेत् तर्हि लक्ष्यवृत्तित्वं नाम लक्ष्य अत्र गौ भवति,
तर्हि गत्वावच्छिन्ने गवी श्रृंगित्वस्य विद्यमानत्वेपि लक्ष्यातिरिक्त स्थले महिषादौ श्रृंगित्वस्य विद्यमानत्वात् यतो हि श्रृंगित्वं न केवलं गवी तिष्ठति अपितु महिषेऽपि तिष्ठति छागादोऽपि तिष्ठति इति कृत्वा लक्ष्यवृत्तित्वे सति अलक्ष्यवृत्तित्वस्य विद्यमानत्वात् श्रृंगित्वं नैव लक्षणं गोर्लक्षणं भवितुम् अर्हति। यतो हि श्रृंगित्वस्य गवीसत्वेऽपि अलक्ष्यभूते महिषादौ श्रृंगित्वस्य विद्यमानत्वात् इदं लक्षणं श्रृंगित्वमिति लक्षणम् अतिव्याप्ति दोषग्रस्तं भवति। अतएव लक्ष्यवृत्तित्वे सति अलक्ष्यवृत्तित्वस्य श्रृंगित्वरूपलक्षणे विद्यमानत्वात् गोर्नलक्षणं श्रृंगित्वम्। एवञ्च अव्याप्ते लक्षणं भवति लक्ष्यैकदेशावृत्तित्वम् अव्याप्ति। यदि गोलक्षणम् अस्माभिः कपिलत्वं गोत्वमिति गोर्लक्षणं स्वीक्रियते तर्हि इदं लक्षणं नैव समीचीनं। कुत इति चेत् अत्र अव्याप्ति दोषः अस्त्येव। तथा हि कपिलत्वं गोत्वमिति यदि उच्यते कपिले भिन्ने गवी कपिलत्वस्य अविद्यमानत्वात् लक्ष्यभूतं तत्त्वं भवति गौ लक्ष्यतावच्छेदकं गोत्वं गोत्वावच्छिन्ने गवी सकलगवी कपिलत्वस्य अविद्यमानत्वात् कपिलगवी कपिलत्वस्य विद्यमानत्वेपि अकपिलगवी कपिलत्वस्य विद्यमानत्वात् भवति अव्याप्ति। अतएव अस्माभिः कपिलत्वं गोत्वं लक्षणमिति गोलक्षणं धर्तुं नैव शक्यते। एवञ्च लक्ष्यमात्रा वृत्तित्वम् असम्भवः भवति। गो एकसभवत्वम् इति लक्षणं नैव समीचीनम्। एकसभवत्वस्य गोर्लक्षणत्वे भवति असम्भवः। कुत इति चेत् गोत्वावच्छिन्ने गवी एकसभवत्वस्य कदापि संभव एव नास्ति। अर्थात् सकलगवी एकसभवत्वस्य अविद्यमानत्वात् लक्ष्यमात्रा आवृत्तित्वात् एकसभवत्वं गोत्वमिति गोर्लक्षणम् अस्माभिः कर्तुं नैव शक्यते। एकसभवत्वं तु तत्र अश्वादौ नाम अश्वे गर्दभे च प्रसिद्धं विद्यते न तु गवी। अतएव श्रृंगित्वं कपिलत्वम् एकसभवत्वम् इति लक्षणत्रयं परित्यज्य शासनावत्वं गोर्लक्षणम् अस्माभिः क्रियते। शासनावत्वं च गो असाधारण धर्मो भवति। अनेन प्रकारेण अत्रापि यत् सामान्यस्य लक्षणम् अस्माभिः क्रियते तल्लक्षणं च अव्याप्ति अतिव्याप्ति असंभव इति दोषत्रय शून्यं भवेत्। तर्हि सामान्यस्य किं सामान्य लक्षणम् इति जिज्ञासायाम् उच्यते मुक्तावलिकारैः। नित्यत्वे सति अनेक समवेतत्वं सामान्यत्वमिति। अर्थात् सामान्य सद्भावे तत्र प्रमाणमपि आदौ प्रदर्शनीयम्। अनुगत प्रत्यय वृत्ति सामान्यम् इति उदयनाचार्यैः यत् प्रदर्शितं तदेव सत्यं तदेव सामान्य सद्भावे प्रमाणम्। अत्र इदमपि वक्तव्यम् केवलम् उदयनाचार्यैः अनुगत प्रत्यय वृत्ति सामान्यमिति नोक्तं प्रशस्तपादाचार्यैरपि तथैव स्वीकृतम्। यतो हि अत्र घटो अस्ति तत्रापि घटो अस्ति तत्रापि घटो अस्ति सर्वेषु घटेषु एकाकार प्रतीति कथं भवितुमर्हति तदर्थम् अस्माभिः घटत्व जाति कल्प्यते। घटत्व जात्या तु अनुगताकार प्रतीति भवितुम् अर्हति। अतएव अनुगत प्रत्यय मात्र वृत्ति घटत्वमेव जाति तदेव सामान्यम्। नित्यत्वे सति अनेक समवेतत्वमिति यत् सामान्यं लक्षणम् अस्माभिः स्वीक्रियते तत्तु घटत्वादौ संगच्छते। कुत इति चेत् घटत्वस्य नित्यत्वात् अनेकेषु घटेषु समवाय संबंधेन विद्यमानत्वात् घटत्वं जाति तदेव घटत्वं सामान्यम्। अनेकेषु मनुष्येषु मनुष्यत्वस्य समवाय संबंधेन विद्यमानत्वात् मनुष्यत्वस्य नित्यत्वाच्च मनुष्यत्वं जातिः तदेव सामान्यम्। अत्र नित्यत्वमिति विशेषणदलम् अनेक समवेतत्वमिति विशेष्यदलम्। तत्र नैयायिकानां मते तु एवं भवति लक्षणे प्रविष्टं यत् पदं भवति तस्य किमपि महत्वपूर्णं प्रयोजनं विद्यते। यथा उच्यते प्रयोजनम् अन्तरा प्रवृत्ति न भवति प्रयोजनम् अनुद्दिश्य न मन्दोऽपि प्रवर्तते
तथैव लक्षणे यत् पदं भवति तदपि किमपि प्रयोजनं प्रदर्शयति। तर्हि अत्र विशेषणपदस्य विशेष्यपदस्य च किं प्रयोजनम् इति जिज्ञासायामुच्यते। यदस्माभिः उक्तं यत्र दोषत्रयशून्यत्वं भवति तदेव लक्षणं भवति, तदेव अत्र प्रयोजनम्। नित्यत्वे सति अनेकसमवेतत्वमिति यत् सामान्यलक्षणं प्रदर्शितं विद्यते, तत्र यदि विशेष्यदलं नोपादीयते अर्थात् अनेकसमवेतत्वमिति पदं नोपादीयते, केवलं नित्यत्वमिति लक्षणं स्वीक्रियते, तर्हि घटत्वादौ तु नित्यत्वलक्षणस्य विद्यमानत्वेपि संगमने अपि आकाशादौ यस्य जातिरेव नास्ति तत्र लक्षणं गच्छति इति कृत्वा भवति तत्र अतिव्याप्ति। यदि नित्यत्वं सामान्यम् इति उच्यते तर्हि नित्यत्वं यथा मनुष्यत्वादौ जातौ विद्यते तथैव गगने अपि नित्यत्वलक्षणस्य विद्यमानत्वात्, गगनस्य द्रव्यत्वात्, गगनस्य जातिरूपा अनाक्रान्तत्वात् भवति तत्र अतिव्याप्ति। तत्र अतिव्याप्ते परिहारार्थम् अनेकसमवेतत्वमिति विशेष्यदलम् अवश्यम् अत्र देयम्। यतोहि गगनस्य एकत्वात् अनेकसमवेतत्वाभावात् न तत्र अतिव्याप्ति, अतएव नित्यत्वे सति अनेकसमवेतत्वं सामान्यलक्षणं स्वीकार्यम्। पुनः उच्यते अनेकसमवेतत्वम् इति कथनेनापि गगने सामान्यलक्षणं नैव गच्छति इति कृत्वा न तत्र अतिव्याप्ति, तर्हि अनेकसमवेतत्वम् इत्येवं लक्षणं स्वीकार्यम्। कुतः? नित्यत्वमिति विशेषणं दलम्। तदर्थमुच्यते यदि नित्यत्वमिति विशेषणं दलं नोपादीयते, अनेकसमवेतत्वं सामान्यमिति सामान्यलक्षणं स्वीक्रियते, तर्हि मनुष्यत्वादौ लक्षणस्य समन्वयेपि संयोगे अतिव्याप्ति। कुत इति चेत् संयोगस्य अनेकत्वात्, अर्थात् अप्राप्तस्य प्राप्ति संयोग भवति, स च अनेकेषु समवाय संबंधेन विद्यमानत्वात्। यथा हस्त संयोगः, घट भूतलयोः संयोगः, अनेन प्रकारेण संयोगः नाना भवति। संयोगस्य त्रैविध्यमपि आचार्यैः गुणप्रकरणे प्रदर्शितं। तत्र अन्यतर कर्मजन्य संयोग भवति, उभय कर्मजन्य संयोग भवति, संयोगज संयोग भवति। अनेन क्रमेण संयोगानाम् अनेकत्वमस्ति। एवं अनेकेषु संयोगस्य समवाय संबंधेन विद्यमानत्वात् अनेक समवेतत्वं संयोगे अस्ति इति कृत्वा भवति संयोगे अतिव्याप्ति। तदतिव्याप्ते परिहारार्थम् उच्यते विशेषणदलं नित्यत्वमिति। यतोहि संबंधो द्विविधः भवति, नित्य अनित्यश्च। नित्य संबंधः समवायः, तस्य चर्चा अग्रे करिष्यते। संयोगस्तु अनित्य संबंधः, अप्राप्तस्य प्राप्ति संयोग भवति। अतः संयोगे नित्यत्वाभावात् संयोगे अतिव्याप्ति वारणाय नित्यत्वमिति विशेषणं दलं देयम्। तथा च गगने अतिव्याप्ति वारणाय विशेष्यदलं, संयोगे अतिव्याप्ति वारणाय विशेषणं दलं च उपात्तम्। पुनः उच्यते विशेष्य दलघटकीभूतस्य पदस्य किं प्रयोजनम्? तदर्थमुच्यते यदि नित्यत्वे सति समवेतत्वम् इत्येवं लक्षणं स्वीक्रियते, अर्थात् अनेकत्वं पदमिति नोपादीयते, तर्हि घटत्वादौ लक्षणसमन्वय संभवेपि। यतोहि घटत्वस्य नित्यत्वात् समवाय संबंधेन घटेषु विद्यमानत्वात् तत्र लक्षणसमन्वय संभवेपि गगन परिमाणे अतिव्याप्ति। कुतः चेत् गगनस्य नित्यत्वात्, गगन परिमाणस्य विभु परिमाणस्य नित्यत्वात्, गगन परिमाणस्य गगने समवाय संबंधेन विद्यमानत्वात्, गगन परिमाणस्य च जात्य अनाक्रान्तत्वात् भवति तत्र अतिव्याप्ति। तदतिव्याप्ते परिहारार्थम् अत्र लक्षणे अनेकत्वं पदं देयम्। गगन परिमाणस्य एकत्वात् अनेकत्वाभावात् अनेक समवेतत्वाभावाच्च तत्र नातिव्याप्ति। अतएव गगन परिमाणे अतिव्याप्ति परिहारार्थम विशेष्य दल घटकी भूतम अनेकत्व पदम अवश्यम अत्र उपादेयम्। पुनः एतादृश लक्षण स्वीकारेपि पुनः उच्यते नित्यत्वे सति अनेक वृत्तित्वम् इत्येवं लक्षणं कार्यं किमर्थं समवेतत्वमिति
पदम उपादीयते तदर्थमुच्यते यदि नित्यत्वे सति अनेकवृत्तित्वम् इति लक्षणं स्वीक्रियते घटत्वादो लक्षण समन्वय संभवेपि अत्यंताभावे अतिव्याप्ति यतो हि नित्य संसर्गाभावत्वम् अत्यंताभावत्वम् अथवा त्रैकालिक संसर्गावच्छिन्न प्रतियोगिता का भावः अत्यंताभावः तत्र लक्षणे भवति अतिव्याप्ति कुत इति चेत् अत्यंताभावस्य नित्यत्वात् अनेकेषु वृत्तित्वात् स्वरूप संबंधेन वृत्तित्वात् तत्र भवति लक्षणस्य अतिव्याप्ति अतः सामान्य लक्षणस्य अत्यंताभावे अतिप्रसक्ति वारणाय अत्र लक्षणे समवेतत्वम् इति पदम् उपादेयम् अत्यंताभावस्य विद्यमानता तु स्वरूप संबंधेन भवति न तु समवाय संबंधेन अतः तत्र अतिप्रसक्ति वारणाय अत्र लक्षणे समवेतत्वम् इति पदम् उपात्तमिति तत्र मुक्तावलिकाराणाम् आशय विद्यते तथा च लक्षणस्वरूपं नित्यत्वे सति अनेक समवेतत्वमिति सामान्य लक्षणं स्फुटं भवति तत्र इदमपि अवधातव्यं तत्र समवेत भिन्न धर्मत्वम् उपाधि भवति स च उपाधि सखंड अखंडोपाधि भेदेन द्विविधो भवति सखंडोपाधि च समवेत वृत्ति अनित्य धर्म विशेष अनित्य व्यक्तिकृत धर्म विशेषः यदा घटत्वादयः तत्र समवाय संबंधेन घटादौ अनित्य घटादिषु विद्यते तत्र घटत्वादय जातयः अनित्य भूतेषु घटादिषु विद्यन्ते अतः घटत्वादय जातयस्तु अत्र सखंडोपाधिभूताः भवन्ति एवञ्च समवेत भिन्न नित्यगत कल्पित धर्म विशेषः अखंडोपाधि भवति यथा गगनत्वादि अनेन प्रकारेण तत्र सामान्य निर्वचनावसरे उपाधिरपि निर्वचनम् आचार्यै प्रकारान्तरेण कृतं परन्तु नित्यत्वे सति अनेक समवेतत्वम् इति यत् सामान्य लक्षणं प्रतिपादितं तच्च सामान्यं तत्र नित्यत्वे सति अनेक समवेतत्वम् इति यत् सामान्य लक्षणं स्वीकृतं तत् सामान्यं कुत्र तिष्ठति न्याय वैशेषिक प्रस्थाने सामान्यं द्रव्य गुण कर्मसु तिष्ठति समवाय संबंधेन यदि द्रव्ये सामान्यं समवाय संबंधेन तिष्ठति तर्हि गगनमपि द्रव्यं भवति तत्रापि गगनत्व जाति भवेत् परन्तु नित्यत्वे सति अनेक समवेतत्वं लक्षणं गगने नैव गच्छति कुत इति चेत् गगनस्य नित्यत्वं परन्तु गगनत्वस्यापि नित्यत्व स्वीकारेपि गगनत्व आश्रय भूतं यद् गगनं तच्च एकम एव तर्हि अनेक समवेतत्वं तत्र नास्ति और गगनत्वं गगने समवाय संबंधेन न तिष्ठति अतः गगनत्वम् अस्माभिः गगनत्वं न जाति इति अस्माभिः स्वीक्रियते परन्तु भवतां मते तु जाति समवाय संबंधेन द्रव्ये तिष्ठति तर्हि गगनस्यापि द्रव्यत्वात् तत्रापि सामान्यं तिष्ठेत् परन्तु तथा न भवति अतः सामान्य लक्षणस्य तत्र अव्याप्ति भवति तदव्याप्ते परिहारार्थं मुक्तावलिकारे उच्यते एक व्यक्ति मात्र वृत्तिस्तु न जातीति अर्थात गगनत्वाश्रयस्य गगनस्य एक व्यक्तित्वात् गगने गगनत्वं न जाति तर्हि किमर्थं नित्यत्वे सति अनेक समवेतत्वम् इति लक्षणं सामान्यस्य कृतं तदर्थं पुनः उच्यते उदयनाचार्यैः यत्र एक व्यक्तित्वम् अस्ति एक व्यक्तौ यत्र जाति नास्ति तत्र जाति बाधकत्वम् अस्माभिः स्वीक्रियते अतएव भट्टाचार्यैः प्रतिज्ञातम् एक व्यक्ति मात्र वस्तुत्व न जाति अपितु जाति बाधकः तत्र के जाति बाधकः इति जिज्ञासायां प्रशस्तवाद भाष्यस्य व्याख्यानावसरे किरणावलिकारैः उदयनाचार्यैः उद्घोषितं व्यक्तेरभेदस्तुल्यत्वं संकरोऽथा नवस्थिति रूपहानिरसंबंध जाति बाधक संग्रह अर्थात व्यक्तेरभेदः तुल्यत्वं संकरः अनवस्था रूपहानि असंबंध इति भेदात् तत्र जाति बाधकः षट् सन्ति तत्र प्रथम जाति बाधको भवति व्यक्तेरभेदः तस्य व्यक्तेरभेदस्य किं सामान्य लक्षणम् इति जिज्ञासायां तत्र उच्यते स्वाश्रय व्यक्ते ऐक्यं व्यक्तेरभेदः गगनत्वं न जाति अपितु जाति बाधकम् यतो हि स्वपदेन अत्र गगनत्वं ग्राह्यं स्वाश्रय गगनत्वस्य आश्रय
गगनं भवति तच्च एकं भवति। अतः व्यक्तेरभेद रूप जाति बाधक सद्भावात् गगनत्वं न जाति। तुल्यत्वं तुल्य व्यक्ति वृत्तित्वं घटत्व कलशत्वयोः कलशत्वं न जाति अपितु कलशत्वं जाति बाधकम्। तुल्यत्वात् एवंच यदि उच्यते घटत्वमेव जातिमास्तु कलशत्वं जातिरस्तु इदमपि वक्तुं न शक्यते। कुतः चेत् शरीरस्य लाघव गौरव दर्शनात्। घटत्व जाति स्वीकारे शरीरकृत लाघवं कलशत्व जाति स्वीकारे तु शरीरकृत गौरवम् इति कृत्वा घटत्व कलशत्वयोर्मध्ये कलशत्वं न जाति घटत्वं तु जाति एव। तृतीयं जाति बाधकं भवति शंकरः। तस्य किं स्वरूपमिति जिज्ञासायामुच्यते परस्परात्यन्ताभाव समानाधिकरण धर्मयोः एकत्र समावेशः शंकरः। भूतत्व मूर्तत्वयोः भूतत्वं न जाति अपितु जाति बाधकम्। तत्र पृथ्वी जल तेज वायु आकाश भेदेन पंचभूतानि सन्ति। पृथ्वी जल तेज वायु मनोभेदेन पंचमूर्तानि सन्ति। आत्मभिन्नत्वे सति विशेष गुणवत्वं तत्र भूतत्वं भवति। यतो हि विशेष गुणा तु पृथ्वी जल तेज वायु आकाश आत्मनि एव विशेष गुणाः तिष्ठन्ति समवाय संबंधेन। एतद् अतिरिच्य अन्येषु द्रव्येषु विशेष गुणाः नैव तिष्ठन्ति। तत्र विशेष गुण निरूपण प्रसंगे के विशेष गुणाः इति जिज्ञासायाम् अस्माभिः उक्तं बुद्ध्यादि षट्कं स्पर्शान्ता स्नेह सांसिद्धिको द्रवः अदृष्ट भावना शब्दा अमी वैशेषिका गुणः। तर्हि आत्मभिन्नत्वे सति विशेष गुणवत्वं भूतत्वम् इति यद् भूतत्वस्य लक्षणं कृतं तच्च लक्षणं पृथ्वी जल तेज वायु आकाशे गच्छति। अतः एव एतानि पंचभूतानि भवन्ति। मूर्तानि च पृथ्वी जल तेज वायु मनांसि भवन्ति। यतो हि क्रियावत्वं मूर्तत्वम् अपकृष्ट परिमाणवत्वं वा। तर्हि परस्परात्यन्ताभाव समानाधिकरण धर्मयो एकत्र समावेश इति शंकर जाति बाधकस्य यद् लक्षणम् उक्तं तत् कथमत्र संगच्छते इति जिज्ञासायाम् उच्यते। भूतत्वं कुत्र नास्ति भूतत्वं मनसि नास्ति मूर्तत्वं च कुत्र नास्ति आकाशे नास्ति। तर्हि परस्परात्यन्ताभाव भूतत्वस्य अत्यन्ताभाव मनसि मूर्तत्वस्य अत्यन्ताभाव गगने च विद्यते। परन्तु भूतत्व मूर्तत्व रूपं यद् उभय धर्मः सच धर्म पृथिव्यादि चतुष्टये विद्यते। अर्थात परस्परात्यन्ताभाव समानाधिकरण धर्मयोः भूतत्व मूर्तत्वयोः एकत्र पृथिव्यादि चतुष्टये विद्यमानत्वात् भूतत्वं न जाति अपितु जाति बाधकम्। एवंच अनवस्था तृतीयं जाति बाधकं भवति। अप्रामाणिक कल्पना समाप्त्य भावः अनवस्था भवति। अस्माभिः घटे घटत्वं जाति स्वीक्रियते। तर्हि घटे घटत्व जाति या स्वीक्रियते अस्माभिः। परन्तु यदि घटत्व जातौ घटत्वत्व इत्याकारिका याति स्वीक्रियते तर्हि अनवस्था भवति। यतो हि घटादौ घटत्व जाति या स्वीक्रियते सा जाति प्रामाणिका। परन्तु घटत्वे घटत्वत्वं घटत्वत्वे घटत्वत्वत्वम् इत्याकारिका यदि जाति अस्माभिः स्वीक्रियते तत्र प्रामाणिकता एव नास्ति। अतएव अप्रामाणिक कल्पना समाप्त्य भावः अनवस्था इति घटत्वस्यैव जातित्वं घटत्वत्वस्य अनवस्थात्मक जातिबाधकम् अस्माभिः स्वीक्रियते। रूपहानि रूपस्य स्वरूपस्य विशेषस्य हानि रूपहानि। अर्थात विशेषस्तु स्वतः व्यावर्तको भवति। अतः विशेषे विशेषत्वं न जाति अपितु रूपहानि रूपं जाति बाधकम्। असंबंध अंतिमं जाति बाधकं भवति असंबंध। तत्र प्रतियोगिता अनुयोगिता अन्यत्र संबंधेन समवायाभावः असंबंध जाति बाधकः। तत्र समवाये समवायत्वम् अभावे अभावत्वं च जाति न स्वीक्रियते। कुत इति चेत् समवाय संबंधस्य अनुयोगीभूतः पदार्थः त्रयः भवन्ति द्रव्य गुण कर्माणि। तत्र द्रव्ये गुणे कर्मणि च समवाय संबंधेन जाति तिष्ठति। अतः समवाय संबंधस्य अनुयोगीभूतः पदार्थः इमे त्रयः प्रतियोगीभूता पदार्थाः भवन्ति पंच द्रव्य गुण कर्म सामान्य विशेषः। यतो हि एते पंच पदार्थाः
द्रव्यम आरभ्य विशेषम यावत् एते पंच पदार्थाः समवाय संबंधेन द्रव्ये तिष्ठन्ति। कुत इति चेत् द्रव्यम द्रव्ये समवाय संबंधं तिष्ठति, यदा घटात्मकं द्रव्यम कपाले समवाय संबंधं तिष्ठति, गुणापि समवाय संबंधेन द्रव्ये तिष्ठन्ति, कर्म पदार्थापि समवाय संबंधेन द्रव्ये तिष्ठन्ति, सामान्यमपि द्रव्ये तिष्ठति, एवञ्च विशेष पदार्था अपि समवाय संबंधेन द्रव्ये तिष्ठन्ति। अतः समवाय संबंधस्य प्रतियोगिभूताः पदार्थाः इमे पंच, अनुयोगिभूताः पदार्थाः द्रव्य गुण कर्माणि च इमे त्रय पदार्थाः भवन्ति। परन्तु समवाय संबंधस्य अनुयोगी समवायो न भवति, अभावोपि न भवति, न वा प्रतियोगी भवति। अतएव समवाये समवायत्वम् अभावे च अभावत्वम् जाति अस्माभिः नाङ्गीक्रियते। अत्र तु असंबंध रूप जातिबाधकस्य सद्भावात्। अनेन प्रकारेण व्यक्तेरभेदस्तुल्यत्वं संकरोऽथा नवस्थिति रूपहानिरसंबंध जातिबाधक संग्रह इति षड् जातिबाधकान् अत्र अस्माभिः यथायथं लक्षणमुखेन षड् जातिबाधकानां स्वरूपम् अत्र उपस्थापितम्। एवञ्च यत् सामान्यम् अस्माभिः प्रतिपादितं तत् सामान्यं कतिविधम् इति जिज्ञासायाम् उच्यते। कारिकामुखेन मुक्तावलिकारैः विश्वनाथ पंचानन भट्टाचार्यैः उच्यते सामान्यं द्विविधं प्रोक्तं परं च परमेव च द्रव्यादित्रिक वृत्तिस्तु सत्ता परतयोच्यते परभिन्ना च जाति सैवा परतयोच्यते व्यापकत्वात् परापि स्यात् व्याप्यत्वात् अपरापि च एतेन ज्ञायते सामान्यं द्विविधं परापर भेदेन द्विविधं भवति। परन्तु ग्रंथांतरेपि अस्माभिः अवलोक्यते सामान्यं त्रिविधम् इति, परं सामान्यम् अपर सामान्यं परापर सामान्यम् इति। तत्र मुक्तावलिकारैः द्विविधम् अत्र उपस्थापितं परसामान्यम् अपर सामान्यम्। परन्तु परापर रूपं यत् सामान्यं विद्यते तस्य सामान्यस्य स्वरूपं प्रकारान्तरेण कारिकायाम् उपपादितं विद्यते। तत्र परत्वं किमिति जिज्ञासायाम् उच्यते परत्वम् अधिकदेशवृत्तित्वं परत्वम्। यतोहि सत्ता समवाय संबंधेन द्रव्य गुणकर्मसु तिष्ठति सदिति प्रतीयमानत्वात्। एवञ्च द्रव्यत्वं द्रव्येव तिष्ठति तर्हि सत्तायाः अधिकदेशवृत्तित्वात् नाम द्रव्य गुणकर्म त्रिषु विद्यमानत्वात् सत्ताया परत्वं स्वीक्रियते। द्रव्यत्वस्य द्रव्यमात्रे विद्यमानत्वात् अल्पदेशवृत्तित्वात् न्यूनदेशवृत्तित्वात् च द्रव्यत्वस्य अपरत्वं स्वीक्रियते। अतएव अग्रे उक्तं व्यापकत्वं परत्वं। व्यापकत्वं नाम अधिकदेशवृत्तित्वं, व्याप्यत्वं नाम न्यूनदेशवृत्तित्वं। तर्हि अधिकदेशवृत्तित्वं परत्वं, न्यूनदेशवृत्तित्वं च अपरत्वं भवति। तर्हि न्यूनदेशवृत्तित्वं कुत्र विद्यते? द्रव्यत्वे विद्यते। अतः द्रव्यत्वस्य सत्तापेक्षया अपरत्वं, द्रव्यत्वापेक्षया परत्वस्य द्रव्यगुणकर्मसु विद्यमाना या सत्ता भवति तस्याः सत्तायाः अधिकदेशवृत्तित्वात् सत्ताया परत्वम् अस्माभिः स्वीक्रियते। परन्तु ते एकत्वं संसूचितं व्यापकत्वात् परापि स्यात् व्याप्यत्वात् अपरापि च। एतेन ज्ञायते पृथ्वीत्वापेक्षया द्रव्यत्वस्य परत्वं, सत्तापेक्षया द्रव्यत्वस्य च अपरत्वम्। अतः द्रव्यत्वे परत्वमपि विद्यते अपरत्वमपि विद्यते। कुत इति चेत् पृथ्वीत्वं पृथ्वीमात्रेव तिष्ठति, द्रव्यत्वं तु नवद्रव्येषु तिष्ठति। अतः पृथ्वीत्वापेक्षया परत्वं द्रव्यत्वे आगच्छति, सत्तापेक्षया च अपरत्वं द्रव्यत्वे आगच्छति। अतः व्यक्तिसापेक्षतया तत्र द्रव्यत्वे परत्व अपरत्वयोः बुद्धि जायते। अतः व्यक्तिसापेक्षत्वात् वैधर्म्य सद्भावेपि तत्र विरोधो नास्ति। अनेन प्रकारेण तै सामान्यस्य स्वरूपं प्रदर्शितम्। एतदनन्तरम् अत्र विशेष पदार्थ स्वरूप निर्वचनम् अस्माभिः क्रियते। तत्र विशेषस्य किं सामान्य लक्षणम् इति जिज्ञासायां कारिकावलिकारैः विश्वनाथ पंचानन भट्टाचार्यैः कारिकामुखेन आदौ विशेष सामान्य लक्षणम् उद्घोषितम् अन्त्यनित्यो द्रव्यवृत्ति विशेष परिकीर्तितः। अर्थात अन्त्यत्वे सति नित्य द्रव्यवृत्तित्वम् एव विशेषः। तत्र विशेष पदार्थ स्वीकारादेव काणादीयं दर्शनं वैशेषिक दर्शनमिति नाम्ना प्रसिद्धं विद्यते। स च विशेषः स्वतः एव
व्यावर्तको भवति। यदपेक्षया विशेषो नास्ति इति मुक्तावली कारणम आशय सतु स्वतएव व्यावर्तकः यदपेक्षया विशेषो नास्ति इति। अर्थात विशेष सद्भावे किम प्रमाणम इति जिज्ञासायाम् उच्यते। यदि विशेषो न स्वीक्रियते तर्हि नित्यद्रव्याणां परस्पर भेदो कथं भवितुम् अर्हति। नित्यद्रव्याणां परस्पर भेद स्थापनाय विशेष पदार्थ स्वीकर्तव्य। यतो हि अनित्य द्रव्येषु जो ही भेद अस्माभिः स्वीक्रियते अवयव भेदात् अवयवीनां भेदः स्वीक्रियते। यथा कपाल भेदात् घटस्य भेदः, तंतु भेदात् पटस्य भेदः अस्माभिः स्वीक्रियते अनित्य द्रव्येषु, परंतु नित्य द्रव्याणि नाम पृथिव्यादि चतुष्टय परमाणु एवंच आकाशादीनां नित्यानां कथं परस्परं भेदो भवेत् तदर्थम् अस्माभिः तत्र विशेष पदार्थ स्वीक्रियते। यतो हि पृथिवी परमाणु जलीय परमाणुतः भिन्नः कुतः तदर्थम् अस्माभिः उच्यते विशेषात्, अतः विशेष पदार्थ स्वीक्रियते। स च विशेषः स्वतः एव व्यावर्तक भवति, तस्य भेदको अन्यत् किमपि तत्त्वं न भवति। अतः अन्त्यो नित्य अन्त्यो नाम अन्त्यो अवसाने वर्तते इति अन्त्य इति मुक्तावलिकारे यद् व्याख्यानं प्रदर्शितं तदपेक्षया अन्य कोऽपि विशेषो भवितुं नार्हति। अतएव विशेष पदार्थ परस्पर नित्य पदार्थानां व्यावर्तनाय अवश्यं स्वीकर्तव्यः। तत्र तैरपि उक्तं ये घटपटादय पदार्थाः सन्ति तेषाम् अवयवभेदादेव परस्परं भेदः, परन्तु नित्यद्रव्याणां भेद स्थापयितुं कश्चन पदार्थः स्वीकरणीयः, स च पदार्थः विशेष एव भवितुम् अर्हति, न अन्य पदार्थः। अतएव अन्त्यनित्य द्रव्यवृत्ति विशेषः विशेषस्य सामान्य लक्षणं फलितं भवति। अनेन प्रकारेण अस्माभिः अस्मिन् पाठ्यक्रमे आदौ सामान्य लक्षणम् उपस्थापितं। तत्र सामान्य लक्षण निर्वचनाय अत्र लक्षणस्य स्वरूपं कीदृशं लक्षणं पर्यवसितं भवितुम् अर्हति, यत्र दोषत्रय शून्यमपि अपेक्षते तादृशीं रीतिम् अत्र स्वीकृत्य नित्यत्वे सति अनेक समवेतत्वं यत् सामान्य लक्षणम् आचार्यैः उपस्थापितं तस्य सदलकृत्यं विवेचनमत्र उपस्थापितम्। एवंच तत्र सामान्य सद्भावे किं प्रमाणं तदपि उपस्थापितम्। एवं प्रकारेण सामान्यस्य दैविध्यं भवितुम् अर्हति, त्रैविध्यं वा भवितुम् अर्हति, तदपि कारिकामुखेन यद् आचार्यैः भाषितं तदपि अत्र उपस्थापितम्। एवंच विशेष पदार्थ सद्भावे का युक्ति तादृश युक्ति पुरस्सरम् अस्माभिः विशेषस्य लक्षणं यथा विश्वनाथ पंचानन भट्टाचार्यैः अत्र उपस्थापितं तद्विषयिणी चर्चापि अत्र उपस्थापिता। एभिः शब्दैरेव अत्र स्वकीयं विषयम् उपस्थाप्य अत्रैव उपरमामि। धन्यवादाः।